माधवाय स्वाहा अस्तौ वृक्षाय केशवाय नमः नारायणाय नमः माधवाय नमः गोविंदाय नमः महाबलराज नमः त्रिविक्रमाय नमः मनाज नमः अक्के गुरवे से वदने गुरवे केशवाय नमः नारायणाय नमः माधवाय नमः ये इनका इधर इधर क्या रे आदिकेनु मन्यस्व अनुमकेनु मन्यस्व सरस्वतेनु मन्यस्व देवसवितप्रसुभा देवसवितप्रसुभा ओम अस्य श्रीरुद्रस्य प्रश्नस्य अघोरभिः अनुष्ठुप्छन्दः शङ्करगणमूर्तिस्वरूपो योऽसावादित्य परमपुरुषश्रेष्ठरुद्रो देवता अग्निकृतनिर्माया मृत्तिकाया कोशतरुत्रिये श्रीरुद्रप्रसादनिर्यते रुद्रहवने नियोगः सकलास्य श्रीरुद्राध्यायस्य श्रीरुद्रो देवता एकागायत्री सुतः तिस्रानुष्ठुभः तिस्रः पङ्कजः सप्तानुष्ठुभः द्वे जगद्यौ श्रीभवानी शङ्करस्वामी देवता दिव्यानुग्रहप्रसादेन समस्तामयबाधानिवारणसिद्धिद्वारा करोनामाङ्कित व्याधिनिवारणसिद्धिद्वारा मनःप्रशान्तता सिद्ध्यते सर्वैराणां यजमानानां लोकसंरक्षणार्थं सर्वोपद्रवनिवारणसिद्धिद्वारा सर्वायुर्सिद्ध्यर्थं ज्ञानवैराग्यसिद्ध्यर्थं सर्वार्थ सर्वोपद्रवनिवारणार्थं श्री परमेश्वर प्रीत्यर्थम रुद्रहवनाख्यं कर्म करिष्ये नमः शम्भवेद अग्निहोत्रात्मने पुष्टाभ्यां नमः योगवेद दशगोर्मासात्मने दत्तनेभ्यां नमः नमः शङ्कराय चातुर्मासात्मने मध्यमाभ्यां नमः महेश्वराय नीरोणवृन्धात्मने अनामिकाभ्यां नमः नमः शिवाय ज्योतिष्ठोमात्मने कनिष्काभ्यां नमः शिवतराय नमःकर्तात्मने गणधरगणवृषाभ्यां नमः नमः शम्भवेद अग्निहोत्रात्मने हृदयाय नमः योगवेद दशगोर्मासात्मने दत्ते स्वाहा नमः शङ्कराय चातुर्मास्यात्मने दीर्घाय विष्णु महेश्वराय नीरोणवृन्धात्मने गमयाय नमः शिवाय ज्योतिष्ठोमात्मने नेत्रराय भूषण शिवतराय सर्वकर्तात्मने अस्त्राय भूर्भुवस्सर्वदिग्बन्धः ध्यानम् ज्योतिस्पाटिकलिङ्गमौलिकरसत्पूर्णेन्द्रवाद्यामृतैः अस्तोगामृतमेकनीर्मलयोर्दानवाकार्यकम् ध्यायेदीक्षितसिद्धये धर्मपदं विप्रोभिलिञ्जयच्छिवम् ब्रह्माण्डव्याप्तदेहा पशुधिमरुता भासमाना भुजङ्गैः अण्डे कालाकलता चलितशशिकला स्कन्दकोदण्डहस्ताः यक्षा रुद्राक्षमाला सरलरूपश्यामभवामूर्तिभेदाः रुद्राश्री रुद्रसूक्त परगणपति भवान् प्रयच्छन्द सौख्यम् ओम शंचमे अमजस्तमे प्रियंचमे कामश्चमे कामश्चमे सोमनसश्चमे भद्रंचमे श्रेयश्चमे वस्यश्चमे यशश्चमे भगश्चमे त्रमणञ्चमे गंगाचमे धक्ताचमे क्षेमश्चमे धृतश्चमे विश्वञ्चमे महाचमे संविच्चमे ज्ञात्रञ्चमे दोषचमे प्रसोषचमे शीरञ्चमे लयश्चमे अर्थञ्चमे मृतञ्चमे विष्णुञ्चमे नामयश्चमे देवादुश्चमे दीर्घाय पञ्चमे मित्रञ्चमे भजञ्चमे सुगञ्चमे श्रीरञ्चमे सूषाचमे सुनिरञ्चमे ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यवौतोत्रिषवे नमः नमस्ते सुधन्वने बाहुभ्यां उदते नमः स्वाहा या श्री रुद्राय नमः ओम या त्रयः शिवतमा शिवं बभूवते धनः शिवाद्रव्यायात वतजानो रुद्रवदय स्वाहा या ते रुद्रशिवादनो घोरावाव्यास्ने तयानस्तनवाशं समयागरिहन्ता भजागजेः स्वाहा यामयङ्करयन्दहस्ते विभर्षस्तवे शराङ्गरत्तदां कुर्मायो मे पुरुषं जगत्स्वाहा श्रेण मनसात्वागिरिजाच्छावदामति यथा नः सर्वमित्यक्तयश्वगो समना असत्स्वाहा मध्यगोतजगत्ता प्रथमो दैव्यो भुजग अनेकस्त सर्वान् जम्भयन् सर्वातेयादुधान्य स्वाहा पदो यस्ताम्रो अर्णवतमभ्रस्तमङ्गलः ये चेमागो रुद्राभिदो दिक्षुश्रासहस्रजोभिजागमहेडीमहे स्वाहा असंयो वसत्पदेनग्रीवो विलोहितः उदयं गोपानदृशन्नदृशन्नदहार्यः उदयनं विश्वाभूतानि सदृष्टो विडयाति न स्वाहा नमोऽस्मरेणग्रीवाय सहस्राक्षाय पीठे अथो येनस्य सत्त्वानां तेभ्यो वर्णमः स्वाहा प्रपञ्चधर्मनस्त्वमभयो रात्रियोर्जाम् याश्रये हस्तैरवपराता भगवो वत्स्वाहा अवतन्त्यधनस्पगो सहस्राक्षसुधे शुधे
इहेर्य हय्यानामकाशवोनस्वमनाभवस्वाहा वेद्य धनकवर्तिना शल्य पानपागोमुता अनेशन्नस्येषम आपरस्य निषङ्गतत्स्वाहा याते हे धर्मेणहस्ते बभूवते धनः तया अस्मान् विश्वतस्त्वमयक्ष्मजा परिभुज स्वाहा नमस्ते अस्मायुधायानातताय धृष्णवे उपाभ्यामुदते नमो बाहुभ्यां तव धन्वने स्वाहा परिते धन्वनो हेतिरस्मान् वृणन्त विश्वतः अथर्वयविधिस्तवारे अस्मन्निधे स्वाहा ॐ नमो हिरण्यवाहवे सेनान्ये दिशान्तरवदये नमः स्वाहा नमो वृक्षेभ्यो हरिकेशेभ्यः प्रचोदनाम्पदये नमः स्वाहा नमः स्वस्मिञ्जराय कृषेमदे पथेनाम्पदये नमः स्वाहा नमो बभ्रजाय विद्याधनेन्नानाम्पदये नमः स्वाहा नमो हरिकेशाय उपवेदने पुष्टानाम्पदये नमः स्वाहा नमो भवस्य हेतेर्गदाम्पदये नमः स्वाहा नमो रुद्राय बलावे क्षेत्राणाम्पदये नमः स्वाहा नमः सोदाय हव्याय वनानाम्पदये नमः स्वाहा नमो रोहिताय स्तपदये वृक्षाणाम्पदये नमः स्वाहा नमो मन्त्रणे वाणिजाय वृक्षाणाम्पदये नमः स्वाहा नमो भवन्तये वारिवस्वदायोधनेनाम्पदये नमः स्वाहा नमो उच्चेभ्योजाय क्रन्दयवेवत्तेनाम्पदये नमः स्वाहा नमः कृत्स्नमेताय तावदे तत्त्वनाम्पदये नमः स्वाहा नमः सामानाय विद्याचरणाभ्याचरीनाम्पदये नमः स्वाहा नमः ककुभाय निषङ्गिने तेनानाम्पदये नमः स्वाहा नमो निषङ्गिनैषधवेदस्कराणाम्पदये नमः स्वाहा नमो वञ्जने परिवञ्जने स्वायोनाम्पदये नमः स्वाहा नमो निजयनवे परिजरायान्यानाम्पदये नमः स्वाहा नमः सकाविभ्यो जघागोमभ्योत्पदाम्पदये नमः स्वाहा नमो समभ्यो नक्कञ्चलभ्यः प्रबन्धानाम्पदये नमः स्वाहा नमो उच्चेतने गिरिधराय कलञ्जानाम्पदये नमः स्वाहा नमः हिमभ्यो दन्तादिभ्यः नमः स्वाहा नमः आजन्वानेभ्यः प्रदधानेभ्यः नमः स्वाहा नमः आयक्षभ्यो द्विजभ्यः नमः स्वाहा नमो स्यभ्यो विद्यभ्यः नमः स्वाहा नमः आचेनेभ्यः शयानेभ्यः नमः स्वाहा नमः स्वभ्यो जाग्रभ्यः नमः स्वाहा नमः स्पृष्टभ्यो धामभ्यः नमः स्वाहा नमः सभाभ्यः सभापतिभ्यः नमः स्वाहा नमः अश्वेभ्यो अश्वपतिभ्यः नमः स्वाहा नमः व्याधिरेभ्यो विविध्यन्तेभ्यः नमः स्वाहा नमः गुणाभ्यः मोहनेभ्यः नमः स्वाहा नमः वत्सेभ्यो वत्सपतिभ्यः नमः स्वाहा नमः प्राणेभ्यो प्राणपतिभ्यः नमः स्वाहा नमो गणेभ्यो गणपतिभ्यः नमः स्वाहा नमो विरूपेभ्यो विश्वरूपेभ्यः नमः स्वाहा नमो महद्भ्यः क्षुल्लकेभ्यः नमः स्वाहा नमो नमोभ्यो देहेभ्यः नमः स्वाहा नमो रथेभ्यो रथपतिभ्यः नमः स्वाहा नमः सेनाभ्यः सेनानिभ्यः नमः स्वाहा नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यः नमः स्वाहा नमः सक्षभ्यो लगारेभ्यः नमः स्वाहा नमः कुलालेभ्यः कर्मालेभ्यः नमः स्वाहा नमः पुण्यश्येभ्यो निषादेभ्यः नमः स्वाहा नमः युगभ्यो दण्डगभ्यः नमः स्वाहा नमो मृगभ्यः शनिभ्यः नमः स्वाहा नमः श्वभ्यः श्वपतिभ्यः नमः स्वाहा नमो भवाय च रुद्राय च स्वाहा नमः शर्वाय च पशुपतये च स्वाहा नमो नीलग्रीवाय च श्रीकण्ठाय च स्वाहा नमः कवर्तिने च व्युक्तकेशाय च स्वाहा नमः सहस्राक्षाय च शतधन्वने च स्वाहा नमो गिरिशाय च श्रीकृष्णाय च स्वाहा नमो नीलस्तमाय च श्रीमते च स्वाहा नमो ह्रस्वाय च वामनाय च स्वाहा नमो बृहते च वर्षीयसे च स्वाहा नमो वृद्धाय च समृद्धाय च स्वाहा नमो अग्रयाय च प्रथमाय च स्वाहा नमः आशवेदाचराय च स्वाहा नमः शीघ्रयाय च शीघ्राय च स्वाहा नमः ऊर्जाय च वत्सन्याय च स्वाहा नमः स्रोतस्याय च दीप्ताय च स्वाहा नमो ज्येष्ठाय च कनिष्ठाय च स्वाहा नमः पूर्वजाय च परजाय च स्वाहा नमो मध्यमाय च प्रगल्भाय च स्वाहा नमो जघन्याय च बुद्ध्याय च स्वाहा नमः स्वाभ्याय च प्रजर्याय च स्वाहा नमो याम्याय च क्षेम्याय च स्वाहा नमो उर्वर्याय च घल्याय च स्वाहा
नमः श्लोक्याय दावसान्याय स्वाहा नमो वन्याय कक्ष्याय स्वाहा नमः श्रवाय प्रजुश्रवाय स्वाहा नमः आशुषेणाय दाशुधाय स्वाहा नमः शूराय दावभिन्नते स्वाहा नमो वर्षिणे रोधिने स्वाहा नमो बिल्विने वचने स्वाहा नमः श्रुताय श्रुतसेनाय स्वाहा नमो दुग्धुभ्याय दाहनन्याय स्वाहा नमो धृष्टवे प्रभृषाय स्वाहा नमो दूताय प्रहिताय स्वाहा नमो निषङ्कने ध्रुवते स्वाहा नमस्ते श्रेष्ठवेदाय धरे स्वाहा नमः स्वागताय सुधर्मणे स्वाहा नमः श्रुत्याय नमध्याय स्वाहा नमः काट्याय रीत्याय स्वाहा नमः सूर्याय सरस्याय स्वाहा नमो दान्त्याय वैशन्ताय स्वाहा नमः कूप्याय दामट्याय स्वाहा नमो वर्षाय दावर्ष्याय स्वाहा नमो मेघ्याय विद्युत्याय स्वाहा नमः दीर्घयाय दातप्याय स्वाहा नमो वाक्याय रेश्म्याय स्वाहा नमो वास्तव्याय वास्तवाय स्वाहा नमः सोमाय रुद्राय स्वाहा नमस्ताम्राय दारुणाय स्वाहा नमः शङ्काय शोदयाय स्वाहा नमः उग्राय भीमाय स्वाहा नमो अग्रे वधाय दूरे वधाय स्वाहा नमो हन्त्रे दहनीयसे स्वाहा नमो वृक्षेभ्यो हरिकेभ्यो स्वाहा नमः साराय स्वाहा नमः शम्भवे तमयो भवे स्वाहा नमः शङ्कराय तमयस्कराय स्वाहा नमः शिवाय शिवतराय स्वाहा नमः स्लेभ्याय कूल्याय स्वाहा नमः पार्याय वार्याय स्वाहा नमः प्रतरणाय चोत्तरणाय स्वाहा नमः आचार्याय लाभ्याय स्वाहा नमः षष्ट्याय कभ्येभ्याय स्वाहा नमः सिकट्याय प्रभाभ्याय स्वाहा नमः यज्ञाय प्रबध्याय स्वाहा नमः किमोचनाय दक्षयणाय स्वाहा नमः कमर्दिने पुरस्तये स्वाहा नमो मोक्ष्याय सुरज्याय स्वाहा नमः सर्व्याय हिरेभ्याय स्वाहा नमः काव्याय करेभ्याय स्वाहा नमः हृदयाय हिरेभ्याय स्वाहा नमः कागोसव्याय रस्याय स्वाहा नमः शुष्याय हरत्याय स्वाहा नमो लोक्याय लोलभ्याय स्वाहा नमः पूर्व्याय सूर्याय स्वाहा नमः पन्याय वर्णसज्ञाय स्वाहा नमो कर्माणाय भिघ्ने स्वाहा नमः आख्यते प्रख्यते स्वाहा नमो कर्किकेभ्यो देवानागो हृदयेभ्यः स्वाहा नमो वृक्षीणकेभ्यो देवानागो हृदयेभ्यः स्वाहा नमो विचिन्वत्येभ्यो देवानागो हृदयेभ्यः स्वाहा नमः आनिर्हतेभ्यो देवानागो हृदयेभ्यः स्वाहा नमः आनिवत्येभ्यो देवानागो हृदयेभ्यः स्वाहा रामे अन्धरत्वदे दरिद्रट्यलोहिता मेधां पुरुषाणां मेधां पुरुषाणां मा भेमा रोमोदे रामकृष्णां स्वाहा याते रुद्रशिवाधनो शिवा विश्वाः भेषरी शिवारुद्रस्य भेषरी दया रामणे देवते स्वाहा इमागो रुद्राय तपदेकवर्धिने क्षयद्वीराय प्रभरामहे मयो प्रधान शब्दद्भवते जलस्वरे विश्वं वृत्तङ्ग्रामे अत्मन्धनाथ स्वाहा क्षयद्वीराय नमधाविधेमते यच्छयो समनधायते पितातस्यामदोरुद्रप्रणीतौ स्वाहा नानो महान्तपदमानो अभ्यगमानो क्षन्तपदमानो क्षितम् नानापदे पितरमोदमातरं प्रियमानस्तनवोरुद्रदेह स्वाहा मानस्तोके तनयेमानायुषमानो घोषमानो वेदनेरजः वीरान्मानो रुद्रभागदोपधे अविष्मन्तो नमसा विधेमते स्वाहा आरात्ते गोक्षदोषे क्षयद्वीराय संप्रमत्वेदे अस्तु रक्षाचरोदयदेव प्रोज्जलादन सर्वयत्सद्विवरः स्वाहा श्रुतङ्गत्तसदय्यवानं मृगण्य भीममुपहत्रमुखं वृडाचरित्रे रुद्रसवानो निन्यन्ते अस्मन्देवबन्धुसेना स्वाहा हरिणो रुद्रस्य हेतर्वर्णत्वबलिद्वेषस्य कर्मदनघायोः अवस्थिरा भगवद्भक्तं स्मवीभक्तोकायतनयाय स्वाहा वीरक्रमशवदो शिवोनस्तमनाभव हरे वृक्षायुधं निधाय कर्मसानाजविनागम्यभ्रताकः स्वाहा विगिरतविलोहित नमस्ते अस्तु भगवः यात्रे सहस्रको हेतयोन्यवत्मन्यमवन्दता स्वाहा सहस्राणि सहस्रदा बाहुवोस्तव हेतयः तासा बीजानो भगवत्पराधीनां खामिभ्यः स्वाहा सहस्राणि सहस्रजोये रुद्रादिभूम्याम् एषागो सहस्रयो जने वधन्वारिदं स्वाहा
अस्मिन् मार्गे नवेन्द्रक्षे भवाधि तेषा कौधात्रयो देव धर्मागतं प्रसत्ताः नीलग्रीवासि दिगन्धाः शर्माधाः क्षमाधराः तेषा कौधात्रयो देव धर्मागतं प्रसत्ताः नीलग्रीवासि दिगन्धा देवो रुद्रा उपस्थिताः तेषा कौधात्रयो देव धर्मागतं प्रसत्ताः ये वृक्षेषु सत्कुञ्जरा नीलग्रीवा विलोहिताः तेषा कौधात्रयो देव धर्मागतं प्रसत्ताः ये भूतानामधिपतयो शिखारकवर्जिनः तेषा कौधात्रयो देव धर्मागतं प्रसत्ताः ये अन्येषु विद्यन्ते पात्रेषु प्रबोधनान् तेषा कौधात्रयो देव धर्मागतं प्रसत्ताः ये पथाम्बदेक्षया हिरवृतायप्युतः तेषा कौधात्रयो देव धर्मागतं प्रसत्ताः ये तीर्थानि पदन्तु सुराबन्धानि संज्ञः तेषा कौधात्रयो देव धर्मागतं प्रसत्ताः ये तावन्तस्य भूयागमस्य दुषोरत्नावदस्थिरे तेषा कौधात्रयो देव धर्मागतं प्रसत्ताः नमोऽस्तेभ्यो ये पृथिव्यामेषामनगरवस्तेभ्यो दशप्रागेतः दक्षिणादिशप्रदेशेतरोदेशेतरोद्भास्तेभ्यो नमस्ते नामणयन्तुतेयं विष्मात् नमोऽस्तेभ्यं भोजं भेदधामि स्वाहा नमोऽस्तेभ्यो ये पृथिव्याये अन्तरिक्षे येषां वादैनमस्तेभ्यो दशप्रागेतः दक्षिणादिशप्रदेशेतरोदेशेतरोद्भास्तेभ्यो नमस्ते नामणयन्तुतेयं विष्मात् नमोऽस्तेभ्यं भोजं भेदधामि स्वाहा नमोऽस्तेभ्यो ये द्वियेषां नमस्तेभ्यो दशप्रागेतः दक्षिणादिशप्रदेशेतरोदेशेतरोद्भास्तेभ्यो नमस्ते नामणयन्तुतेयं विष्मात् नमोऽस्तेभ्यं भोजं भेदधामि स्वाहा यम्मकैर्यामहे सुगन्धं पुष्टिवर्धनो उर्वारुकमिबन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा यो रुद्रो अग्नौ यो अक्षरो सतीशो यो रुद्रो विश्वाभुवना वेदतस्मै रुद्राय नमो अस्तु स्वाहा एते सहस्रमयीनं भाषामृत्योमत्याय हन्तवे ताल्यज्ञस्य मादिया सर्वानवजिलामहे मृत्यवे स्वाहा स्वाहा प्राणानां ग्रन्थरसरुद्रोमाविधान्तकः तेनान्नेनाभ्याजस्वा नमो रुद्राय विष्णवे मृत्युर्मे पाहि स्वाहा विष्णु सतोषदेनावखण्डवाङ्ग्रः हिम्नेर्वाजे विराट्स्वाहा पादस्तमे प्रवस्तमे परिदस्तमे अमृतस्तमे दीतिस्तमे पदस्तमे पुरस्तमे श्लोकस्तमे श्रावस्तमे स्मृतस्तमे ज्योतिस्तमे समस्तमे प्राणस्तमे पानस्तमे ध्यानस्तमे सस्तमे चित्तंचम आधीतंचमे वाक्तमे मनस्तमे दिक्षतमे श्रोत्रंचमे दक्षतमे प्रत्यमे ओजस्तमे सहस्रम आदिस्तमे जरातम आत्मातमे तनुस्तमे धर्मतमे वर्मतमे ज्ञानतमे स्थानतमे परोकुंचतमे शरीरानतमे स्वाहा ओम जयक्षंजमाधिपत्यंजमे वन्यस्तमे भामस्तमे मस्तमे महत्तमे देवाजमे हेमाजमे वरिमाजमे प्रतिमाजमे पुष्पाजमे द्राभयाजमे वृद्धजमे वृद्धजमे सत्यंजमे संधानमे नरजमे धनजमे वदस्तमे कैलाजमे बोधस्तमे ज्ञानंजमे दृष्टमांजमे सोकंजमे सुगंजमे वित्तंजमे वेद्यंजमे भूतंजमे भविष्यंजमे सुगंजमे सुधंजमे अंधंजमे अभ्यंजमे गुप्तंजमे गुप्तंजमे मदिष्टमे समदिष्टमे स्वाहा जय विजयस्तमे प्रियंजमे कामस्तमे कामस्तमे गोमस्तमे वक्रंजमे श्रेयस्तमे वस्यस्तमे यजस्तमे भगस्तमे द्रवणंजमे दंतात्मे धर्तात्मे क्षेमस्तमे दुर्गस्तमे विस्पंजमे महात्मे संवित्तमे ज्ञात्रंजमे सूत्रमे प्रसूत्रमे जनिंजमे नजुस्तमे अपरितमे मृदंजमे यशवंजमे नामजितमे जीवातुष्टमे दीर्घाय पंचमे नमस्त्रंजमे भयंजमे सखंजमे हेरंजमे सुषादमे सुदरंजमे स्वाहा ऊर्जमे सोमदानमे वृषमे रसस्मे भदनमे वृधनमे दक्षिणमे वेदस्मे वृक्षमे वृष्टिमे जयत्रमे मोहभेद्यमे रहितमे राजमे वृष्टिमे वृष्टिमे विभुजमे प्रभुजमे भोजमे भोजस्मे भोगंजमे भोगंजमे क्षरस्मे गोजवास्मे नंजमे क्षत्रमे बृहस्मे नवास्मे मादास्मे द्रास्मे मुत्यास्मे Jova asme bodhuma asme mudra asme pringa vasme navasme श्यामाका asme nivara asme swaha asme mustikaasme grayasme prabhadaasme sikadaasme manatpadayasme heranyajme yasme sisanjme trabhajme श्यामजमे लोहजमे jistme avasme वीरधर्म वटदयस्मे कृष्टपत्यंजमे कृष्टपत्यंजमे ग्राम्यास्मे पशव आरण्यास्ते जन्येन कल्पन्तां वित्तंजमे युक्तिस्मे भूतंजमे भूतिस्मे वसजमे वसतस्मे कर्मजमे शक्तिस्मे अर्थस्मे एमस्तम इतिस्तमे गतिस्तमे स्वाहा अज्जस्तमे इंद्रस्तमे दामस्तमे इंद्रस्तमे ददातमे इंद्रस्तमे दरत्तमे इंद्रस्तमे भोजानमे इंद्रस्तमे बृहत्पदस्तमे इंद्रस्तमे मित्रस्तमे इंद्रस्तमे वरुणस्तमे इंद्रस्तमे पश्चातमे इंद्रस्तमे धागातमे इंद्रस्तमे विष्णुस्तमे इंद्रस्तमे विष्णुतमे इंद्रस्तमे मरुदस्तमे इंद्रस्तमे विश्वेतमे देवा इंद्रस्तमे पृथिवीतमे इंद्रस्तमे अंतरिक्षन्तमे इंद्रस्तमे ज्योतिस्तमे इंद्रस्तमे दिशस्तमे इंद्रस्तमे मूर्धातमे इंद्रस्तमे प्रजापतिस्तमे इंद्रस्तमे स्वाहा
दुष्टमे रश्मिष्टमे दाभ्यष्टमे धिवदष्टमो भागं दुष्टमे अंतर्यामष्टमे इंद्रवाजलष्टमे मैत्रावरणष्टमे अश्विनष्टमे प्रतिप्रस्थानष्टमे शुक्रष्टमे वन्ध्येजम आग्रजनष्टमे वैश्वदेवष्टमे ध्रुवष्टमे वैश्वानष्टमे विग्रहाष्टमे दिग्राह्याष्टमे इंद्राष्टमे वैश्वदेवष्टमे वरुत्तरीयाष्टमे महेन्द्रष्टमे आदित्यष्टमे सावित्रष्टमे दारस्वरष्टमे पौष्णष्टमे पार्थिवदष्टमे हार्योजनष्टमे स्वाहा अष्टमे बृहष्टमे वेदिष्टमे धिष्ठयाष्टमे श्रुतष्टमे श्रुताष्टमे ग्रावाणष्टमे स्वरवष्टमे उपरवाष्टमे धीषवनेष्टमे द्रोणकलशष्टमे वागब्जाष्टमे पूतभृत्यम आधवनीयष्टमे अग्निधग्धमे वृद्धानन्दमे ग्रहाष्टमे सदष्टमे पुरोडाशाष्टमे वशताष्टमे वृद्धष्टमे स्वगाकारष्टमे स्वाहा अग्निष्टमे धर्मष्टमे कष्टमे सूर्यष्टमे प्राणष्टमे स्वमेधष्टमे पृथिवी समेत दुष्टमे दुष्टमे यौष्टमे चक्वरे रङ्गल योगिषष्टमे यज्ञेन कल्पन्तामृष्टमे सामचमे स्तोमष्टमे यदुष्टमे दीक्षाचमे तपष्टम अतुष्टमे प्रतञ्चमे होरात्रयोर्वृष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पे स्वाहा ॐ गर्भाष्टमे वत्साष्टमे त्यविष्टमे त्यवीटमे दित्यवाट्यमे दित्योहीटमे पञ्चाविष्टमे पञ्चावीटमे त्रिवत्सष्टमे त्रिवत्साटमे त्रिजवाट्यमे त्रिजोहीटमे वृक्षवाट्यमे वष्टौहीटमे उक्षाटमे वशाटमे नभट्यमे वेहट्यमे निद्वान्त्यमे धेनुष्टमे आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां बाणो यज्ञेन कल्पतां ज्ञानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां गुप्तोक्त्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पेतां स्वाहा एकादशमे दशरष्टमे पञ्चदशमे सप्तदशमे नवदशमे एकादशदशमे त्रयोदशदशमे पञ्चदशदशमे सप्तदशदशमे नवदशदशमे एकविंशतिदशमे त्रयोविंशतिदशमे पञ्चविंशतिदशमे सप्तविंशतिदशमे नवविंशतिदशमे एकत्रिंशतिदशमे त्रयस्त्रिंशतिदशमे चतुस्रष्टमे षोडशमे द्वादशदशमे षोडशदशमे विंशतिदशमे चतुर्विंशतिदशमे अष्टाविंशतिदशमे द्वात्रिंशतिदशमे षट्त्रिंशतिदशमे चत्वारिंशतिदशमे चतुश्चत्वारिंशतिदशमे अष्टाचत्वारिंशतिदशमे द्वादश प्रथमश्च द्वितीयश्च कृतश्च समश्च मूर्धाव्यष्टियस्यान्त्याजनस्यान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च स्वाहा ॐ निनादे भोर्मणर्यग्नेर्बृहत्मदृक्षामदानिशकं सद्विश्वे देवासो उक्तवार पृथिवीमादम्मावाहिकं देर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुपदिष्यामि मधुपदे देवेभ्यो वाजमुद्यागमो स्रोजान्यां मनुष्येभ्यस्तम् देवावन्तु नो भाजी पितरोणमदन्तु स्वाहा ओम शांति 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 नारायणाय नमः सहस्रेर्षा पुरुषः सहस्राक्ष सहस्रपात् भगवन्ति स्फुटो कृत्वा अत्यदष्टतराङ्कुलग् स्वाहा वेदं सर्वं यद्भूतं यच्छभव्यं उदामृतत्वस्येषानः यतन्नेनाभिरोहति स्वाहा एतावानस्य महिमादोज्जालावश्यपूरुषः पादो विश्वा भूतानि जपादस्यामृतं दिवि स्वाहा भवते पुरुषः पादो स्यः भवात् पुनः ततो विष्पुञ्जक्रामदो शासनानशने अभिस्वाहा धिराणजायता धिरागोपधिपुरुषः स जातोऽत्यर्च्यता पश्चाद्भूमिमुखो पुरस्वाहा यत्पुरुषेण हविषा देवा इन्द्रमदं वदा वसन्तो अस्याधीराज्यं ग्रीष्मयध्वशरद्धवि स्वाहा सप्तास्यासन्वर्धयः त्रिसप्तसमुदः कृताः देवायज्ञन्दन्वानाः अपघ्नन् पुरुषं पशुं स्वाहा यज्ञं बहिः शुक्रोत्पन्नो पुरुषं जातमकृतः तेन देवाय दन्दा साध्यार्षयष्टये स्वाहा तस्माज्ञात् सर्वभूतः सम्भदं वृषदाज्यं वृषोकस्ताकश्चक्रेव विज्ञान आरण्यान् ग्राम्याश्रये स्वाहा तस्माज्ञात् सर्वभूतः सामान्यजज्ञरे छन्दागोजज्ञरे तस्मात् एतस्मात् स्वाहा तस्मादायन्ता एकेशो भयावतः गावो हजन्ते तस्मात् तस्मात् जाता देवय स्वाहा यत्पुरुषं यदधो कथिधाव्यकल्पयन्नं भङ्गिमस्यो बाहो कामूरूपाना उच्यते स्वाहा अस्य मुखमासीत् बाहुरादन्यकृतः पूर्वतदस्य यद्वैस्यः पद्भ्यागुसूत्रोदान्त स्वाहा चन्द्रमामनसो जातः यक्षो सूर्यो अजायता मुखादन्तश्चाग्निश्च प्राणात् वाजरजायत स्वाहा आसीदन्तरिक्षं विष्णोज्योत्सवत्पदा पद्भ्यां भवन्ति श्रोत्रादोद्धा लोकागम् अकल्पयन् स्वाहा वेदाहमेतं पुरुषं महान्तम् यद्यवन्नन्तमस्तु पारे सर्वाणि रूपाणि विजित्य धीरः
नामानि कृत्वा विजदास्ते स्वाहा चक्रः प्रविद्वान् प्रतिषष्टवस्त्रः तमेवं विद्वान् अमृत इह भवति नान्यः पन्था अयनाय विद्यते स्वाहा युक्तमैदं देवाः तानि धर्माणि प्रथमान्यासन्नते हनागं महिमान् सृजन्ते तत्पूर्वे साध्याः सन्ति देवाः स्वाहा ॐ नमो नारायणाय नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा सम्भोगः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तकाधि तस्य त्वष्टाभिनधरूपमेति तत्पुरुषस्य विश्वमादानमग्रे स्वाहा एताहमेतं पुरुषं महान्तम् आदित्यवन्नं तमसः परस्तादुतमेवं विश्वानपते भवति नान्यपन्था विद्यते जनाय स्वाहा प्रजापतिस्तरदिगर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा प्रजानन्दयो नमो मरीचीनां परमिच्छन्ति वेदस्य स्वाहा देवेभ्याधिपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋषाय ब्राह्मणे स्वाहा अजं ब्राह्मणजनन्दः देवाग्रे स्वयं ब्राह्मणो विद्यादतस्य देवा सन्वते स्वाहा ईश्वरे लक्ष्मीस्य पत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्मिनव्यात्तं स्वाहा मणिषाण स्वाहा ॐ नमो नारायणाय हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा महालक्ष्म्याय नमः अश्वपूर्वान्नथमद्यां हस्तिनादप्रबोधिनीं प्रियं देवीमुपह्वजे श्रीर्मा देवीरुषदां स्वाहा हिरण्यप्राकारा मार्गलां ज्वलन्तीं वृत्तां सर्पयन्तीं अग्ने श्रीरां पद्मवन्नां नमोपह्वजे श्रियं स्वाहा चन्द्राप्रभासां यशसाधरन्तीं श्रियं लोके देवदुष्टामदारां तां लक्ष्मीदेवीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य धां त्वां वृणे स्वाहा यज्ञवन्नेतमसोऽधिजातोपनस्तदस्तव वृक्षोऽधविल्वः तस्य फलानि प्रधानतन्तु मायान्तरायाश्च बाह्याः लक्ष्मी स्वाहा तुमां देव सखः कीर्तिस्तमनिना सह रात्रभूतोऽस्मि रात्रेऽस्मिन् दीप्तमध्यं ददातु मे स्वाहा ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् नित्यपुष्टाङ्गरेजिनी ईश्वरीको सर्वभूतानान्ताभिहोपये श्रियं स्वाहा ममाकुमुदिं वाचि सत्यमसीमहि वसुना पूर्वमन्नस्य महेश्वरी स्वाहा प्रजाभूतामयि सम्भवकर्तव श्रियं वासय मे कुले मातरं पद्ममालिनीं स्वाहा स्लिग्धानि बृहेत् देवीं मातरं श्रियं वासय मे कुले स्वाहा यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ममावः जातवेदो लक्ष्मीमुपगामिनीं यस्यां हिरण्यं प्रभोज्ञापोदात्यो स्वाहां युद्धेजं पुरुषाणहं स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा वेदसे सनवामसामराति यतो दुर्गानि विश्वानादेव सन्धन्तुरिता जग्गे स्वाहा मन्यवन्नान्तमधात्मवन्तीं वैरोजनीं कर्मफले जुष्टां दुर्गां देवी गोशरणमहं प्रपद्ये सुतरसितरसे नमः स्वाहा जाम्यो अस्मान् स्वस्ति भरति दुर्गानि विश्वा पूष्ट पृथ्वी बहुलान पृथ्वी भवातोका यज्ञजाविषयो स्वाहा विश्वानिनो दुर्गः जातवेदस्सिन्धन्ननामादुरिताति वर्षे अग्नेः त्रिवर्मनसा तृणानो अस्माकं बोध्यविता धनौनां स्वाहा सनः परशतति दुर्गान् विश्वाक्षामत्येवो अतिदुरितात्यक्ति स्वाहा यज्ञादिकमेज्ञो भरे सुधनाच्च होतानुभ्यश्च दत्सि स्वाञ्च आग्ने तनवं विप्रजस्वास्मभ्यं दशोभटमादस्व स्वाहा तन्दवेन्द्रविष्णोरणसञ्चरेम नागस्य पृष्ठमभिसंवसा नो वैष्णवीं लोक इह मादयन्तां स्वाहा कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् स्वाहा यस्ते मन्यो विधर्मद्रसाजगताभोजपुष्यविस्पमार्जक आज्ञामुदा समार्जन्मया आदिजा सहस्रतेन सहसा सहस्रद स्वाहा भागवता स्वाहा ॐ मञ्जुरिन्द्रो मञ्जुदेवासुदेव मञ्जुरः दावरणो जातवेदाः मञ्जुं विषटीलदेवादेव्या पाहिनो मञ्जोतपदासुरोजा स्वाहा मया अभिमन्यो तपसस्तवी
यां तपसा दुजा विजयशत्रुन अमित्रः वृत्रः तस्यः तविश्वाः सोन्याभरा हस्ताः वाम्यमन्यो अभिभूत्यो स्वयंभूर्भावो अभिमादिशाः विश्वदर्शनसह दिस्सः आवानत्वात् जप्रतनात् धेहि स्वाहा अभागस्सन्नपवरे एतो स्मृतवक्रत्वा आत्मजस्य प्रदेतः तद्वा आमन्यो कृतस्य हीनाहो स्वासनो वर्धयाय देहि स्वाहा अयत्ने अपूर्वे शर्मान् प्रदेजेन सह विश्वधायः अन्यो वृत्रेणभिमामानो सहना वदस्यो नतवो ध्यापे स्वाहा अभिप्रेह दक्षिणतो भवामेधा वृत्राणजङ्घना बभूवि योगितेधरणं मध्वोऽग्रभागुकां सुप्रथमाभिभावस्वाहा वयामन्यो सन्धवानजनादो धनावरत्वः तिग्मेजमहायुधा सन्तुजाना अभिप्रियं वदरो अट्टिरो स्वाहा सहस्रसेनानेर्नस्तूरे हुतजेधि अत्वाय शत्रून् विभजस्ववेदकोजो विमान विमृथो अनुदस्म स्वाहा सहस्वमन्यो अभिमादिवत्मे रजं गृणन्द्र हिशत्रोड उग्रं देवाजो नन्वानुरुद्धे देवतं नयदेगजत्वं स्वाहा एको बहुनाम समन्विते गतोपिशं विशं नभजे संकृताभि अकल्परत्वया आदिगाभयज्यमन्तं घोषो श्रीजयाय कृष्णहे स्वाहा शाश्वतेन्द्र इवावप्रभो स्मारण्योऽधिवापवेह प्रियन्ते नाम सहरे वृणीमतिभित्पादमुत् संयतः बभूथ स्वाहा आभूत्या सहजावद्रुपादिकृतः दीर्घर्ष्यभिभूत उत्तरम् तत्वा नो मन्यो कामेद्ये महाधनुष्य पुरुहूत संकृति स्वाहा साम्नष्टन्धरमुभयं समाकृतवस्त्वभ्यं दत्तां वरुणष्टमन्योः भियं तथा नाहुतजयत्रमपराः तदा सोऽपनिलयन्तां स्वाहा धन्वनागा धन्वनादिज्यजेम धन्वना तीव्रा समदो ओदजेम धनिश्रुतो ओर्पगामन्त्रणो धन्वना सर्वा प्रतिशो ओदजेम स्वाहा शान्ता शुभमन्तरिक्षद्यो देव्यभयन्नो अस्तु शिवाभ्यः प्रतिशबुद्धिजो नाभो विश्वतः परिमाणं सर्वतः शान्तिः दाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो रामचन्द्र प्रचोदयात् स्वाहा आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् स्वाहा श्रीरुद्र जपावसाने विनियोग श्रीरुद्र हवन जपावसाने विनियोगः नमः शम्भवेदाग्नो प्राप्तने कृष्णाभ्यानमामजो भवेदा दर्शपूर्णमासात्मने दर्शनी ध्यानमा नमः शङ्कराजमास्यात्मने नित्यमाध्यानमा मजस्कराय गुरुवरदात्मने नामध्यानमा नमः शिवाजिका ज्योतिष्ठोमात्मने कृष्णा ध्यानमा सर्वराज सर्वज्ञ कृष्णात्मने कृष्णाभ्यानमा नमः शम्भवेदा नमः शिवाय पवित्रमात्मने सत्ययाय पुरुषोत्तराय अस्मराय भगवत भगवती गुरुका ध्यानम आपादान भस्त्रान ब्रह्मांडमा विश्वज्योतिष्पादिकलिंगम मोदक पुण्यद्वार काम करिए हस्तोग्राम रुद्रोपदीन मुद्राम वाचन दिवम यदि चतुर्दय द्रुपदम विश्वविद्य देक्षम ब्रह्मांड व्याप्तया मदे प्रजा भागमाना विजये अंडकाला कवता कृतजुला चंद्रकोल हस्ताः यक्षासनाश्रमाः अनुरूप शाम्भवमुद्रेदाः रुद्राश्रे रुद्रोत्तरपुरद्वार परिच्छन्द सर्वक्षरम् ओम तरंगा परिवार देवता मनंकरिष्ये आवाहित देवताभ्य इदं नमः आवाहित देवताभ्य इदं नमः ओम तत्त्वयाम ब्रह्मणा मुद्रान् स्मरास्ते नमो हविः हेरमानो वृणेह बोद्धर्जगो धरानहाय प्रमोजे स्वाहा ओम ब्रह्मा देवानां पदवे कवीनां जगत्प्राणां मैदौ मृगानां सेनोद्धानागस्वशर्पणानागो सव पवित्रवत्येद्रेभं स्वाहा रणो देवी सरस्वती वाचेभिर्वादिनीपति श्रीरामविद्रयवतु स्वाहा सरस्वती सहित ब्रह्मण इदं नमः ओम इदं विष्णुविक्रमे त्रयः समोढवत्यवागोधुरे स्वाहा सर्वमिदतगुणा प्रमन्तो चित्रधीरामन सावाजमग्रता रासखाय सख्यानि जामते भद्रैजान् लक्ष्मीर्निहताधिपाति स्वाहा लक्ष्मीनारायणाय नमः कदुर्गाय प्रदर्शे वेठोत्तमाय तप्यसे ओजे वृषत्तमगो हृदय स्वाहा श्रीरुद्राय नमः अपौपस्मस्य गौरीमिमाय सदानितक्षत्ये भवते सा चतुष्पदी अष्टावदे नववदे भोविले सहस्राक्षरः प्रवेव्यमन् स्वाहा गौरी सहित श्रीरुद्राय नमः ओम
मसोमराति यतोनतः तवेदः शततु दुर्गानि विश्वानामेव सन्धुर्ता चेक्य स्वाहा दुर्गा परमेश्वरी लोकपालकाय नमः गणपति को हवामहे कविंकवीनाम पुरुषवस्तमो ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पदान शृण्वन्नोदभित्रे ददातु स्वाहा गणपति लोकपालकाय नमः क्षेत्रस्य गुणावधिको श्रीकाविश्वं मोदयत्पादुरावणाधीतुषे स्वाहा क्षेत्रपालक लोकपालकाय नमः प्रभयामहे ततो भयं वृधे मघवं चेक्षितवदन्न भूतये विद्विषा विमृधोजहि स्वस्तिदा विलपदरपत्रहारिपदोजहि कृषेन्द्र पुरवेदन स्वस्तिदा भयं स्वाहा भयंकराय नमः भास्तो ते प्रजानि यत्मान् स्वावेदो अन्वेवो भवानः यत्मे महे प्रदन्नादिशत्पदन्नहे धित्विदेशं जलिष्पदे स्वाहा भास्तो पुरुषाय नमः आ कृष्णे नरकसा वर्तमानो निवेशयन् नवतमर्जनञ्जा हिरण्यजयेन सदा धेना देवोया आदिभवनां पश्यन् स्वाहा तोदं प्रणीमहे होदारं विश्ववेदधम् अस्य यज्ञस्य सुखदग्ध स्वाहा तादृनाद प्रजस्य विहितमान कृत्यसे ओजे महत्तमगोहदे स्वाहा अपौपस्मस्य अधिदेवता प्रतिदेवता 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 रुद्रसेना सूर्यग्रहाय नमः आप्याय स्वसमेतते विश्वदस्य विष्णुया भवावादस्य संगते स्वाहा अप्सुमेतो ब्रवीरं गंधर्व विश्वान भेदा अंजन विश्वशं भवनामस्त विश्ववेदरी स्वाहा गौरीनिवासरणां छद्येकपदे दुर्देशा चतुष्पदे अष्टापदे नवपदे बहुवर्षी सहस्राक्षरा परमेव्यो नमः स्वाहा अधिदेवता प्रतिदेवता चंद्रग्रहाय नमः अग्नितमोऽर्धा देवग्रहप्रदेव्यायो अपायगौरेदागौषधिन्मध स्वाहा निवेशने यच्छामि सर्वप्रधा स्वाहा क्षेत्रस्य जनावयो हिदेन वरियामुदे कामश्वं बोधयित्वादुरावणाधीतुषे स्वाहा अधिदेवता प्रत्यब्धि देवता सहिताङ्गारग्रहाय नमः उद्बोध्य स्वामेन्द्रयागचेर्वष्टाभूते सर्वोदयधावयञ्च पुनः ब्रह्मस्वामितमय्यवान् मन्दानागो सहित्वैदन्तमेकत्व स्वाहा यमश्रुतक्रमे त्रेधानसुरे पदावो मूढमत्यमागुधरे स्वाहा सहस्रशीर्षाभ्यः सहस्राक्ष सहस्रवासो विश्वदावत्तात्तदुःसत्यहाङ्गरक्त स्वाहा देवता प्रत्यदेवता सहितबद्धग्रहाय नमः बृहस्पते अदयतयो ग्रहात् युवद्विभागकृतवर्तिने जोयत्येन यच्छमसप्तपुण्यावतस्मादत्रवणिधे चित्रक्त स्वाहा धर्मज्ञानं प्रथमं पुरस्तात् विषयसृजोवे नमः धिया उपवासस्य विष्ठा सदस्ययो वसदश्चपि वत्स्वाहा इन्द्रको विश्वस्प्रेमा महेन्द्रेभ्यः अस्माकमस्तकेन स्वाहा अधिदेवता प्रत्यदेवता सहितबृहद्विग्रहाय नमः शुक्रन्ते अन्यज्ञ ददन्ते अन्यद्विषुरूपे हरिद्योरिवासे विश्वाहिमायावदस्तधामो भद्रादे भूषन् निहराजस्त स्वाहा रानी मासरा धर्मते महामश्रवा प्रत्यस्या परञ्जन सामरदेवति स्वाहा यपायसु रुद्राचार्यादे अभिवस्वतस्या प्रणे देवशोदशर्मन्नाभिवासन् देवयस्य जिह्ना स्वाहा अधिदेवता प्रत्यदेवता सहित शुक्रग्रहाय नमः क्षन्नस्तमदोर्यः यम्वाजो वा परमावस्तुध स्वाहा आयं यमाय सोमदेवाय हरि नमः यज्ञोपचक्रपिलोकारं स्वाहा अयां देवत्वदेना निन्या विश्वाजातानि परितापभूपायत्कामास्ते होमस्तन्नोऽस्तमयज्ञस्यां कृतयोर्येनाग स्वाहा अधिदेवता प्रत्यदेवता सहित शनैश्चरग्रहाय नमः कयानश्चित्राभवदोते सदावदस्कधा कयाजुष्टिरावृताकसः स्वाहा आयं ओम कृष्णक्रमे मातृपुरः पतरञ्च प्रयन् शुभ स्वाहा सर्वेभ्यो एकेन धिरीमनो ये अन्तरिक्षे ये द्विवेभ्यः सर्वेभ्यो नमः स्वाहा अधिदेवता प्रत्यदेवता सहित राहुग्रहाय नमः केतं कृण्वन्न देवेभ्यो मर्या वेदे सर्वजद्धजायधा स्वाहा सचित्रजत्वं तदयं नमस्कारजत्रं क्षत्रजत्रमं योधां जत्रं भयं वरवीरं बृहत्तञ्जनजत्राभिर्कृतयो स्वाहा देवानां मतभिः कपीनां शर्वप्राणां वैरो मृगानां सेनारुद्धानागस्वधर्मणानागोदाव पवित्रमध्ये दरेभन् स्वाहा देवता प्रत्यदेवता सहित केतुगणाय नमः आदित्याय सोमाय मंगलाय बुधाय च गुरुशुक्रसराहवे केतवे नमः स्वाहा आदित्याय गुरुग्रहदेवताभ्ये नमः మరి ఇక్కడ నక్షత్రాలు వస్తున్నాయి మీ నక్షత్రం ఏదైతే ఆ నక్షత్రాన్ని స్మరణ చేసుకోవడం ఓం అగ్నయే స్వాహ కృత్తికాభ్య స్వాహ అంబాయై స్వాహ రుద్రాయై స్వాహ విదవ్యై స్వాహ భద్రయన్యై స్వాహ మేఘయన్యై స్వాహ మరజయన్యై స్వాహ సుపడీకాయై స్వాహ కృత్తికానక్షత్రదేవతాయై అగ్నయై నమః ఓం ప్రజాపతయే స్వాహ रोहिणी स्वाहा रोजमानायै स्वाहा प्रजाभ्य स्वाहा रोहिणी नक्षत्रदेवतायै प्रजापतये नमः ओम सोमाय स्वाहा
ओम रुद्राय स्वाहा आर्द्राय स्वाहा बिंबमानाय स्वाहा पशुभ्यः स्वाहा आर्द्रा नक्षत्र देवतायै रुद्राय नमः ओम अदित्यै स्वाहा वरुणः स्वाहा ओम अदित्यै स्वाहा वरुणः स्वाहा भूभुत्यै स्वाहा प्रजायै स्वाहा देवतायै आदित्याय नमः ओम बृहस्पतये स्वाहा ईशाय स्वाहा ब्रह्मवत्सलाय स्वाहा पुष्यमी नक्षत्र देवतायै बृहस्पतये नमः ओम सर्पेभ्यः स्वाहा आश्लेषाभ्यः स्वाहा अंधशुकेभ्यः स्वाहा आश्लेषा नक्षत्र देवताभ्यः सर्पेभ्यः नमः ओम पितृभ्यः स्वाहा मघाभ्यः स्वाहा नघाभ्यः स्वाहा कलाभ्यः स्वाहा अर्धदेभ्यः स्वाहा नक्षत्रदेवतायै पितृभ्यः नमः ओम आर्यभ्यः स्वाहा फल्गुणीभ्यः स्वाहा पशुभ्यः स्वाहा पूर्व फल्गुणी नक्षत्रदेवतायै भगायै नमः पूर्व फल्गुणी नक्षत्रदेवतायै आर्यम्यै नमः ओम भगाय स्वाहा फल्गुणीभ्यः स्वाहा श्रेयाय स्वाहा उत्तर फल्गुणी नक्षत्रदेवतायै भगाय नमः सवित्रे स्वाहा हस्ताय स्वाहा नटते स्वाहा प्रणते स्वाहा प्रयच्छते स्वाहा प्रतिगृह्णते स्वाहा हस्ता नक्षत्रदेवतायै सवित्रै नमः ओम कृष्णे स्वाहा चित्रायै स्वाहा प्रजायै स्वाहा चित्रा नक्षत्र देवतायै कृष्णयै नमः ओम वायवे स्वाहा निश्यायै स्वाहा आमचाराय स्वाहा अभिजित्यै स्वाहा नक्षत्र देवतायै वायवे नमः ओम राशिभ्यः स्वाहा विशाखाभ्यः स्वाहा श्रेष्ठाय स्वाहा अभिजित्यै स्वाहा देवतायै इंद्राभ्यां नमः ओम मित्राय स्वाहा मित्राय स्वाहा अनुराधेभ्यः स्वाहा मित्रधेयाय स्वाहा अभिजित्यै स्वाहा प्रतिष्ठां देवतायै मित्राय नमः इंद्राय स्वाहा ज्येष्ठाय स्वाहा अभिजित्यै स्वाहा ज्येष्ठा नक्षत्रधिष्ठां देवतायै इंद्राय नमः प्रजापतये स्वाहा अभिजित्यै स्वाहा मूला नक्षत्रदेवतायै प्रजापतये नमः ओम अद्य स्वाहा स्वाहा समुद्राय स्वाहा कामाय स्वाहा अभिजित्यै स्वाहा पूर्वाषाढ़ा नक्षत्र देवतायै अद्य नमः ओम विश्वेभ्यो देवेभ्यः स्वाहा आषाढाभ्यः स्वाहा अनवलेयाय स्वाहा अजित्यै स्वाहा उत्तरा नक्षत्र उत्तराषाढ़ा नक्षत्र देवताभ्यो विद्येभ्यो देवेभ्यो नमः ओम ब्रह्मणे स्वाहा अभिजिते स्वाहा अभिजिते स्वाहा ब्रह्मलोकाय स्वाहा अभिजित नक्षत्र देवतायै ब्रह्मणे नमः ओम विष्णवे स्वाहा श्लोकाय स्वाहा श्रुताय स्वाहा श्रवणा नक्षत्र देवतायै विष्णवे नमः ओम वसुभ्यः स्वाहा श्रेष्ठाभ्यः स्वाहा अग्राय स्वाहा प्रणीत्यै स्वाहा नक्षत्र देवताभ्यो वसुभ्यै नमः ओम वरुणाय स्वाहा वरुणभिषणे स्वाहा यज्ञेभ्यः स्वाहा नक्षत्र देवतायै वरुणाय नमः ओम अदेकपदये स्वाहा रोष्णपदेभ्यः स्वाहा तेजसे स्वाहा ब्रह्मवर्चसाय स्वाहा पूर्वाभाद्रा नक्षत्र देवतायै अजय एकपदाय नमः ओम अहये बुद्धियाय स्वाहा प्रोक्षपदेभ्यः स्वाहा प्रतिष्ठायै स्वाहा नक्षत्र देवतायै अहे बुद्धियाय नमः ओम भूते स्वाहा रेवत्यै स्वाहा पशुभ्यः स्वाहा देवते नक्षत्र देवतायै पुष्पाय नमः ओम अश्विभ्यः स्वाहा अश्वभ्यः स्वाहा श्रोत्राय स्वाहा श्रुत्यै स्वाहा देवतायै
अपवर्णेभ्याय नमः ओम यमाय स्वाहा अपवर्णेभ्यः स्वाहा राज्याय स्वाहा अभिजित्यै स्वाहा अन्ये नक्षत्र देवतायै यमाय नमः ओम पौर्णमास्ये स्वाहा कामाय स्वाहा आगत्यै स्वाहा पौर्णम्याय नमः ओम कलये स्वाहा भूतेभ्यः स्वाहा आगत्यै स्वाहा आगत्यै स्वाहा कृष्ण चतुर्थी देवतायै कलये नमः ओम आस्यायै स्वाहा कामाय स्वाहा आगत्यै स्वाहा आगत्यै स्वाहा अमावास्या देवताभ्यो पितृभ्यः नमः ओम तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् स्वाहा ओम नमोऽस्तु सर्पेभ्यो जयकेतु पृथिवीमनो ये अन्तरिक्षे ये निमितेभ्यः सर्पेभ्यो नमः स्वाहा मेघरत्वैर समायुतैः कालेन हरित्वनामन्नैः इन्द्रायाहि सहस्रयुग अज्ञर्विभ्रात्रिवसनः राजश्वेतसिकदृगः संवत्सरो विशोवर्णैः नित्यास्तेन्द्रास्तवा सुब्रह्मण्यो स्वाहा सुब्रह्मण्य स्वामिनः जन्मः नमनागनागेश्वर स्वामिनः जन्मः तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दिः प्रचोदयात् स्वाहा वृषभध्वजाय नन्दीश्वराय नमः तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो वरुणः प्रचोदयात् स्वाहा अक्षिराजं गरुत्मन्ताय नमः नागेश्वराय विद्महे अनसूयेश्वराय धीमहि तन्नो जगत्पिता प्रचोदयात् स्वाहा जगदम्बाजी विद्महे नागेशवत्यै च धीमहि तन्नो अनसूया प्रचोदयात् स्वाहा दयापूर्त्यै च विद्महे अनसूयात्मजायै च धीमहि तन्नो हैमवती प्रचोदयात् स्वाहा ओम इंद्रं वो विश्वतस्परि हवामहे जनेभ्यः अस्माकमस्मगेव लस्वाहा इंद्रं दिक्पालकाय नमः अग्निं उदप्रणेमहे होदारं विश्वमेधम् अस्य यज्ञस्य सुकृतं स्वाहा अग्निं दिक्पालकाय नमः यमायतोमकं संतयमाय होदा हविः यमतमः यथा गच्छत्यग्निलो दानकृत स्वाहा दिक्पालकाय नमः मोषणपरा अपराधग्रहणावदेत अतेष्णतृष्णया सह स्वाहा इमं मे वर्णश्रुतिर्भवत्याजमणया स्वामवस्यराजके स्वाहा अमवायवदस्पते पश्चुर्जातं तद्भुता अपांस्यावृणीमहे स्वाहा सोमो धेनु सोमो अर्वन्दमानुवो सोमो वीरङ्कर्मण्यं ददातो साधन्यं विदच्चको सुभेदं विदुष्क्रमणयो ददातु तत्त्वै स्वाहा ईशानं जगतस्तस्थुषस्पदो निर्ममोसयो महे प्रजा ओषाढो यथावेद समसद्रुधे रक्षता वायुरब्धस्वस्तये स्वाहा निष्ठा देवो न सविता ऊर्ध्ववानस्य सरिताय तञ्जिभिर्माघद्भिर्विक्मयामहे स्वाहा स्वानामृते भद्रताक्षरादिवेशने यक्षाद शर्म सम्प्रदा स्वाहा विना भूधा कुन्दोर्यं भजतो तदविषाहं भोजातमुत्तमस्य मानानां स्वाहा అది నైవేద్యం అది ఉంచేసే పావుగంటలో పూర్ణాంతి కార్యక్రమం జరగబడుతుంది కావున వేంచేయవలసిన భక్తులందరూ కూడా ఆలయానికి వేయించేసి పూర్ణావతి కార్యక్రమాన్ని దర్శించి అలానే కలశోద్వాసన కలశోదకాన్ని మీరందరూ కూడా ప్రోక్షణ చేయించుకోవాల్సిందిగా ప్రార్థన. జయ హో మాతా శ్రీ అనసూయ రాజరాజేశ్వరి శ్రీమరాజ్ఞి हरे नाना स्वाहा चिताजल मातृ स्वाहा विद्याजल मागुतम स्वाहा आगुताजल मागुतम स्वाहा आगुत्याजल मागुतम स्वाहा विज्ञाताजल मागुतम स्वाहा मदनानां निर्वसकस्पस्य आत्मोप्रहति हरे नानां निर्वसकचेकर मदनानां निर्वसकस्पस्य आत्मोप्रहति रुद्राय रुद्राय नमः अस्य कर्माणां मुद्रिका संयत्नां मुद्रिनामः
विजायोगं करिष्ये ओम सिद्धिं स्वाहा विद्याय नमः चित्तं स्वाहा विद्याय नमः आपोजं स्वाहा आपोदाय नमः आपोजं स्वाहा आपोज्याय नमः विज्ञानं स्वाहा विज्ञानाय नमः विज्ञानं स्वाहा विज्ञानाय नमः मनस्क स्वाहा मनसै नमः चक्रेश स्वाहा चक्राय नमः दरसस्त स्वाहा दरजाय नमः पूर्णमास स्वाहा पूर्णमासाय नमः सहस्र स्वाहा हृदय नमः हृदय स्वाहा रुद्राय नमः प्रजापतिर्प्रजानन्दादृष्णे प्रातःसत्कृतनादेव तस्मै विष्णुः सर्वास्त्रसंयो अभूव स्वाहा प्रजापतये नमः अज्ञातबोधा नामधर समाप्त ब्रह्मण कुञ्जत्रे स्यामानिस्याम रोदयास देवो जागस्वाहा देवोधा नामधर ब्रह्माण्डो ज्येष्ठा नामधर सामर्थ्यं ज्येष्ठा नामधर जमप्रदेव्या दिव्याधिपते नमः सूर्यभाजरान्तरिक्षस्याधिपते वायुवायन्तरिक्षस्याधिपते नमः सूर्योधिपते नमः चन्द्रमा चन्द्रपदे नक्षत्राणां देवते नमः बृहस्पतिर् ब्रह्मणोऽधिपते समापस्तिं बृहस्पतये ब्रह्मणोऽधिपते नमः मित्रसत्यानां देवते समापस्तिं मित्राय सत्यानां देवते नमः वर्णोपामधिपते समापस्तिं वर्णायापामधिपते नमः समुद्रस्रोत्यानामधिपते समापस्तिं समुद्राय स्रोत्यानामधिपतये नमः नकुंसाम्राज्यानामधिपते समापस्तिं वर्णाय साम्राज्यानामधिपते नमः सोममुष्टिनामधिपते समापस्तिं सोमायुष्टिनामधिपते नमः सविताप्रसभानामधिपते समापस्तिं सोमायुष्टिनामधिपते नमः सविताप्रसभानामधिपते समापस्तिं सवित्रे प्रसभानामधिपतये नमः रुद्रपशूनामधिपते समापस्तिं पशूनामधिपते नमः अपौपस्पृश्यात्मष्टारूपाणामधिपते समापस्तिं अष्टे रूपाणामधिपतये नमः विष्णुपर्वतानामधिपते समापस्तिं विष्णवे पर्वतानामधिपतये नमः अष्टे रूपाणामधिपतये नमः विष्णुपर्वतानामधिपते समापस्तिं विष्णवे पर्वतानामधिपतये नमः मरुतो जनानामधिपतये यस्तेमावत्वस्मिन् मरुद्भ्यः गणानामधिपतये नमः पितरपितामहः परेवरेतुता आस्तुतामहः हेमावता पुत्रादिभ्यो पुत्रादिभ्यो देवेभ्यः जन्म मम अन्तरात्मतरामात्मकं गर्भस्तस्योषधयो सरसा ऊर्जं सहितं ब्रह्मक्षत्रं वा दुरायुधं ब्रह्मक्षत्रं वा आदरस्मै स्वाहा सायर्दान्यद्य गन्धर्वाय नमः वदेभ्यो सर्वभ्यो नमः सगुम्भितो सगुम्भितो विष्णुसामादोजो गन्धर्वत्वस्य परेजो तरतः आजोनाम सहितं ब्रह्मक्षत्रं वा दुरायुधं ब्रह्मक्षत्रं वा आदरस्मै स्वाहा सूर्याय गन्धर्वाय नमः स्वाहा हरेभ्यो सर्वभ्यायुभ्याय नमः सुक्षते सुषुम्ना सूर्यरश्मिश्चन्द्रमा सूर्यरश्मिश्चन्द्रमा गन्धर्वत्वस्य नक्षत्राण्यं सर्वतो वेगयोनाम सहितं ब्रह्मक्षत्रं वा दुरायुधं ब्रह्मक्षत्रं वा आदरस्मै स्वाहा सूर्यस्मै चन्द्रमसे गन्धर्वाय नमः स्वाहा नक्षत्रेभ्यो सर्वभ्यो वेगुरुभ्याय नमः भोज्यस्सु बन्धो यज्ञो गन्धर्वत्वस्य दक्षिणानं तत्तस्तवानाम सहितं ब्रह्मक्षत्रं वा दुरायुधं ब्रह्मक्षत्रं
तस्मै स्वाहा उच्चते सुपर्णा यज्ञाय गन्धर्वाय नमः स्वाहा नक्षत्रेभ्यो प्रजाभ्यो सर्वभ्यो उच्चसुपर्णो स्वाभ्यस्वाहा दक्षिणाभ्यो सर्वभ्यो नवाभ्यः नमः प्रजापति विश्वकर्मा मनो गन्धर्वस्तस्य सामान्य नाम स इदं ब्रह्मक्षत्रपादराय ब्रह्मक्षत्रं तस्मै स्वाहा प्रजापति विश्वकर्मणे मनसे गन्धर्वाय नमः स्वाहा सामेभ्यो सर्वभ्यो वन्यभ्यः नमः शिरो विश्वके दावातो गन्धर्वस्तस्यावो सरसोबुधानाम स इदं ब्रह्मक्षत्रं तस्मै स्वाहा जिराजतुल्ये बाबाय गन्धर्वाय नमः स्वाहा भ्यो सर्वभ्यो बुधाभ्यः नमः भवनस्य तेजस्य भवनस्य पदये नमः परमेष्ठिः परमेष्ठिर्हृदये गन्धर्वाय नमः विश्वस्मां सर्वभ्यो भूभ्यः नमः सुक्षतिसुभोदरभद्रभद्रभद्रभान् धर्मस्तस्य विद्युतो सरदोर्जोडाम स इदं ब्रह्मक्षत्रं वादरा इदं ब्रह्मक्षत्रं वादस्मै स्वाहा सुक्षतये सुभूतये भद्रकृते सुपर्वते पर्जन्याय गन्धर्वाय नमः विद्युद्भ्यो सर्वभ्यो लुभ्यः नमः दूरे हेतरमृजो मृत्युर्गं धर्मस्तस्य प्रजा सरदो भेरुवो नाम स इदं ब्रह्मक्षत्रं वादरा इदं ब्रह्मक्षत्रं वादस्मै स्वाहा दूरे हेते गुडयां देवाताय गन्धर्वाय नमः प्रजाभ्यो सर्वभ्यो वीरुभ्यः नमः चारकपणे काशी कावो गन्धर्वस्तस्याधयो सरदशोर्यन्ते नाम स इदं ब्रह्मक्षत्रं वादरा इदं ब्रह्मक्षत्रं वादस्मै स्वाहा कामे कृपणकाशिने कामाय गन्धर्वाय नमः स्वाहा सर्वभ्यः शोधयन्तीभ्यः नमः सनो भवनस्य पते यस्य त उपरि गृहामिहता गुरु ब्रह्मणे अस्मै क्षत्राय महिजन्मय स्वाहा भवनस्य पतये ब्रह्मणे नमः प्रजापतिं मनसा ध्यायन् प्रजापते स्वाहा प्रजापतये नमः भू स्वाहा अग्नये नमः भुव स्वाहा वायवे नमः सुव स्वाहा सूर्याय नमः ओम यदस्य कर्मणो అక్కడ అన్నం పెట్టింది ఉంటుంది అది కాదు చుక్కులో ఉంటుంది పెద్ద కర్రలో ఇక్కడనే ఇక్కడ అది కుడి చేతిలోకి తీసుకో చిన్నది ఎడం వైపు పెట్టి కుడి చేతి ఎడం వైపు పెట్టేసి చిన్నది పక్కన పెట్టేసుకో అక్కడ ఎడం వైపు పెట్టేసుకో అటువైపు ఓం యదస్య కర్మణో కిరీటంజద్వాన్యోని మహాకరం అగ్నిష్టత్స్విష్టకృద్విద్వాన్ యదస్య కర్మణో కిరీటంజద్వాన్యోని మహాకరం అగ్నిష్టత్స్విష్టకృద్విద్వాన్ సర్వగ్రస్విష్టకం సూదం కరోతి స్వాహా అగ్నయే అదంతా వేసి దానిలో మిగలకూడదు అగ్నయే స్విష్టకృత ఇదం నమః శమ్యా పక్కన పెట్టేసుకోండి శమ్యా పూర్య బహిపరిధయ మీ ముందర ఉన్న సమధ తీసుకోండి మధ్యమ పరిధింపు శృత్య చేసేసి హస్తాభ్యాం ఇది ఉత్తరంలోది హస్తాభ్యాం యుగపత్రహరణం శ్రాద్ధస్యమంగారేషు భవతి యుగపత్ విసృజేత్ ఆఘాత సమిధౌ ప్రహృత్య రెండు అది కూడా ఉత్తరంలో కూడా ఆఘాత సమిధౌ ప్రహృత్య విసృజేత్ ఉత్తరంలో ఇంకో సమిధం హస్తాభ్యాం మితరౌ యుగపత్ విసృజేత్ పక్కకి మెదలు పెట్టేసి రెండు పక్కకి అటుపక్క వేసి విసృజేత్ ఆఘాత సమిధౌ ప్రహృత్య తనుభ్య వేసి తనుభ్య ఇదన్న నమ దర్భ్యామిత్రదర్భ్యగ్రమదాయ ఓం తనుభ్య నమ దర్భ్యామిత్రదర్భ్యగ్రమదాయ విశ్వాన్ దేవానంద్య సకస్రావాగ్నామి భవతి ఓం అస్మిన్ ప్రకృతే కర్మణి జ్ఞాతాజ్ఞాతాని సకల దోష నిరహరణార్థం అనాత్మానత్రయ కర్మాణ్యతిరిక్త కర్మవిపర్యాస ప్రాయశ్చిత్తార్థం అగ్నే సత్పన్నో అగ్నిహి స్వరాక్షర పదవృత్తివర్తనో ప్రాయశ్చిత్తార్థం ఆభ్యర్థి వామజలో ప్రాయశ్చిత్తార్థం ఇదం విష్ణుస్త్రయంబకమితి అత్రిమూర్యం ప్రాయశ్చిత్తార్థం విశ్వాసైతి స్కందాదిదోష ప్రాయశ్చిత్తార్థం నమస్కాంతి నిన్నాభిందాదిదోష ప్రాయశ్చిత్తార్థం జన్మ ఆత్మ ఇది సమస్త భయాద్యుపద్రవదోష ప్రాయశ్చిత్తార్థం నిరహరణ సమస్త భయాద్యుపద్రవదోష నిరహరణార్థం పునరగ్నిశ్చక్షురిది అగ్నిపదార్థ ప్రాయశ్చిత్తార్థం పురస్కారిత్యాది సర్వ ప్రాయశ్చిత్తార్థం భూత్ఫులస్వర్గీయామి ఇది ఉపమానయ ధ్రువేణాద్యమాదాయ వేస్తుండు అనాజ్ఞాం
हिवेत यथा तक् स्वाहा पुरन्दो यज्ञो यज्ञं पुरन्ददा नेतरस्य कल्पयत्वो एकाग्रात्मक स्वाहा यत्पा कत्रा साधेन रक्षण यज्ञस्य मन्त्रदेवताः अग्निष्टोत्थोदाः कुलविद्यानन्दि दुष्टो देवागुं वदशोजात स्वाहा निरोजा स्वाहा पन्नो केवलस्वत्वान् देवस्य हेडोविजासिष्टाः दिष्टोपन्नितमशोजानो विश्वाद्वैरागो ध्रुवमुद्यत्मत् स्वाहा अग्निवर्णाभ्यावदनुमा सम्पन्नोऽग्ने भवदीने दुष्टो अस्यामुषदोऽव्यष्टो अवयक्ष्मणो वरुणकं प्राणो वीहमृडेकुं दोहवन एधित्वाः अग्निवर्णाभ्यावदनुमा आभिर्गीर्भिः आभिर्गीर्भिर्जतो नमो नमाभ्याय हरिभववर्धमानः यदा स्तोत्रभिहोमहि गोत्राविदातु भोषणभागवतसेस्यां स्वाहा इंद्राज हरिपदयदनुमा इदं विष्णुपदक्रमे त्रयधामदलेपनं नमोनमस्वागोदरे स्वाहा विष्णुवैदनुमा त्रयम्बकद्विडामहे कण्डपुष्पवर्धनं उर्वारकम्य पापन्धनां मृत्योर्कुक्षे यमामदात् स्वाहा त्रयम्बकायदनुमा यद्विद्वागुंसो यदविद्वागुंसो मुग्धा कुर्वन् प्रत्युदः अग्निर्मातस्मादेव श्रद्धा देवीतं भागस्वाहा अग्नये श्रद्धा देव्यायदनुमा अस्काद्यो पृथिवीमुस्कान् स्कन्नेमा विश्वाभुवना स्कन्नो यज्ञः प्रजनयतु अस्काजनप्राजने अस्कन्नाद्यान् देवशाः अस्कन्नात्मं श्रीमहि स्वाहा स्कन्नाद्यो देवताभ्यैदनुमा जन्म आत्मा विद्नाभूतर्कस्मत्पराः आद्यातवेदावदर्शनिः स्वाहा इंद्रादिभ्यो देवताभ्यैदनुमा पुनरग्निश्चक्षरदात्ममहेन्द्रो प्रात्पदे अग्नेन्द्र बृहस्पत्यश्विभ्यैदनुमा अग्नेन्द्र बृहस्पत्यश्विभ्यैदनुमा पुनस्वादित्या पुनस्वादित्या रुद्रावसवस्सविन्धनां ब्रह्माणो रुद्रेथ यज्ञैः भजे रत्नं धर्मबद्धयत्तु सत्या सन्दर्जमानस्य कामा स्वाहा अग्नेये वसनीतायदनुमा ओम भूर्भुवस्व स्वाहा प्रजापतयदनुमा अस्मन् प्रकटे क्रमणे प्रायश्चित्तं करिष्ये कृपेणाद्यमादाय भुव स्वाहा वाजवैदन्नुमा हस्तौ प्रक्षाल्य आचम्य अरे नाना पशुभु अधिకంగా తీసుకొని ओम ओम भू ओम भुवावकुं स्वाहा ओम महावन्दनः ओम भुवावकुं सत्यं ओम दक्षवज्रवरेण्यं भगवो देवस्य देवी धियाजन प्रचोदयात् धियाजन प्रचोदयात् ओमा बोध्यो दीर्घामृतं ब्रह्म भूर्भुवस्वरं विष्णुर् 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 विष्णुर्विष्णुः ओम विष्णुर्विष्णुः संकल्प प्रभृति एतावत्पर्यन्तं नाना प्रकारेण संभावित सकल दोष निरहरणार्थं सर्व प्रायश्चित्तं करिष्ये श्रुवेणाज्यमादाय ओम भूर्भुवस्सुवः स्वाहा प्रजापतये नमः श्री विष्णुवे स्वाहा श्री विष्णुवे परमात्मने नमः रुद्राय पशुपतये स्वाहा रुद्राय पशुपतये इदं नमः विशिष्टायां शुभतिथौ श्री परमेश्वर प्रीत्यर्थं होमसात्पुण्यार्थं पूर्णाहुतिं महोष्ये पूर्णारोमद्रव्याधिष्ठानदेवताभ्यो नमः समस्तोपचारान् समर्पयामि नैना వేయిస్తున్నావా కాదు కర్వాన్ని బుద్ధిమంతులు చేయాలని అదేర్మమకృష్ణాః అనుమదేర్మమకృష్ణాః సరస్తదేర్మమకృష్ణాః దేవతల ప్రాసావీః అరే నాన్న అక్కడికి వెళ్ళి అగ్నేయ మీరు ముందు నడవండి పదుపు కుంకాలు అవన్నీ ముందు వెళ్ళాలి తర్వాత పూర్ణ ద్రవ్యం వచ్చింది అలానే वर्चोभिहवेश्वस्तु भजन्तेन्धानास्तनुवं पुषेम सत्यं नमन्तां प्रतिहर्षदस्रस्वयाध्यक्षेण प्रदनागजेम
मम देवा विहवेशन्तु सर्वचिन्तावन्तो मरुतो मम अनितमर्पोपमस्तु मह्यं वातः भवताङ्कागे अस्मिन् देवात्रवणमादिनन्तां मय्या धीरस्तु मयि देवहूतिः दैव्या होतारापनिहन्तपूर्वे विश्वाद्यामतनुवादिवापुरीराः मध्यञ्जयन्तु मयानि हव्याकूतिस्तद्यामनतो मे नस्तु येनो मालिकाङ्कटमज्जनाः विश्वे देवसो अधिभूतुतामि देवी ऋषणप्रणोतास्ते अग्निर्मन्युं प्रजनतं पुरस्तादुलभ्यो गोपाः परिवाहि नद्रौ अर्जुन्योगुन्दजगदपुनस्ते मैदा आञ्जन्तं बहुलाग्ने सदो हरिओ मेदिनन्त्वा ॐ हिरण्यवर्णां अग्निं सुवर्णवेदवदनां लक्ष्मी जातवेदो महावः कामहावहजातवेदो हिरण्यं विद्येदं पुरुषानहम् अष्टपूर्वान्नमस्यां प्रमोदिनीं श्रियन्देवीं वक्वये श्रीर्मा देवी दुर्गां काम्रोन्मिदानिरण्यप्रान् वरन्दीं वत्तां वयन्दीं विद्महे विष्णुपत्नी धीमहि तन्नो प्रचोदयात्। पुरुषः सहस्राक्ष सहस्रपाद
విరాడజాయత విరాజోధిమూరుజః సజాతో పట్టుకోవాలనిపిస్తే పట్టుకోండి అదే పట్టుకోవాలనుకుంటే పట్టుకో నాకు పర్వాలేదు జాతవకృతః తేన దేవాయజంత संबोध पृथिव्यैरसाच विश्वकर्मणः శృతి ఆద్యం పూరయిత్వా నేను అన్న ఆద్య పాత్రను ఇక్కడ తీసుకొని ఇక్కడ నిలబడు ఏకం ద్వే త్రీణి చత్వారి పంచ షట్ సప్త అష్టౌ నవ దశ ఏకాదశ నవాదశ దాంట్లో కూడా తీసుకోండి ఓం సప్తదే అగ్నే సమధ సప్త జిత్వా సప్తర్షయ సప్తనామ ప్రజాని సప్తహోత్ర సప్తధాత్వా జదంతి సప్తయో దేవాప్రణస్వాహృదేన స్వాహా అగ్నయే సప్తవతైరన్న మమ పక్క వచ్చేసేయండి పూర్ణావతి పట్టుకోండి ఓం ఓర్మాహుతిముత్తమాయుహోతి సర్వం सर्वं वेदाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति देवदेवोत्तमाय देवदासार्वभौमाय अखिलाण्डकोटिब्रह्माण्डनायकाय श्रीव
वल्लभाम्बा समेत श्री महागणपति स्वामिने नमः कुंकुमफल यज्ञेश्वराय नमः कुंकुमफल तांबूल सहितां महापूर्णाहुज समर्पयामि नमः स्वाहा बोलो यज्ञेश्वर भगवान की ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः वीरैर्वेदसदांसस्तनोभिः यजेम देवहितर्यरायुः स्वस्ति न पूजा विश्ववेदाः स्वस्ति नस्तात् अच्छिवलः स्वस्ति न बृहस्पतिर्दधातु नमस्ते కట్ట ఒకటి తీసుకురా పెద్ద కట్ట ఒకటి తీసుకొస్తే ఇవ్వండి వీటి పట్టుకుంది అది పట్టుకోండి పట్టుకుంటే పొట్టిదిమ్మా పట్టుకుంటారు ఆగ్నేయ అస్మాన్ విశ్వాన్ దేవ భజనాన్ విద్వాన్ विश्ववेदाः ओम गणानां त्वा ब्रह्मण
एकाच मे तिस्रश्च मे पंचच मे सप्तच मे नवच मे एकादशच मे त्रयोदशच मे पंचदशच मे सप्तदशच मे नवदशच मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पंचविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशतिश्च मे त्रयस्त्रिंशतिश्च मे चतुस्रश्च मे अष्टौच मे द्वादशच मे षोडशच मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशतिश्च मे चतुर्विंशतिश्च मे चत्वारिंशतिश्च मे चतुश्चत्वारिंशतिश्च मे अष्टाचत्वारिंशतिश्च मे द्वादशश्च प्रथमश्च वयश्च क्रतुश्च नवश्च मोक्षाश्च भुवनश्च भुवनश्च स्वाहा हर नमः पार्वतीपतये बोलो यज्ञेश्वर भगवान की बोल गणेश महाराज की जय हो माता श्री अनसूया राजराजेश्वरी जय हो माता श्री अनसूया राजराजेश्वरी श्री जय हो माता श्री अनसूया राजराजेश्वरी श्री परात्परी जय हो माता श्री अनसूया राजराजेश्वरी श्री परात्परी ओम हैमा नमो हैमा श्री हैमा जय हैमा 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 अनसूयेश्वर नमो नमो श्रीनागेश्वर नमो नमो अनसूयेश्वर नमो नमो श्रीनागेश्वर नमो नमो अनसूयेश्वर नमो नमो श्रीनागेश्वर नमो नमो नमः पार्वतीपतये राजा रामचंद्र महाराज की पवन सुत वीर हनुमान की वीर धीर शूर पराक्रम आंजनेय स्वामी की जय जय श्री राम श्री राम महादेव की जय मोतेश्वर की जय जगतपिता नामनगार की जय विश्वपालिनी माता की जय आद्य पात्रस्य परतो विद्य ఇంకా చాలా ఆద్య పాత్రస్యోత్తరతో విశిష్య మనం అదేర్మం అటు జరిగిన ఇటు చూడు అక్షతోదకై ఇప్పుడు కూడా ఈశాన్యం ఆగ్నేయం వైకుంఠేనే రావాలి అక్షతోదకై పునః పూర్ణయిత్వా అర్థం ముట్టుకోవద్దు सदस सम्मेत्यभिमंत्रिया अभिमंत्रिजनय नीलणी सदस सम्मे भूया सर्वं मे भूया पूर्णमसि पूर्णं मे भूया अक्षत मामे श्रेष्ठः येन देवा पवित्रेण आत्मानं प्रदे सदा तेन सहस्रधारेण पावमान्य पुनन्दमा राजापत्यं पवित्रं शतवद्यामनो हिरण्मयो तेन ब्रह्मविदो वजं भूलं ब्रह्ममणिमहे इन्द्रस्वरीति सामाप्नातु सोमस्पस्यावरणस्वीच्या अजमो राजा अब्रह्मणातु ब्रह्मात्मा मूर्तिर्यापनातु प्राच्या अंशदेवार्तजो माद्यन्तां दक्षिणायां दिशमासा पितरो माद्यन्तां प्रतीच्या अंशुरा पितरो माद्यन्तां उदीच्या दिशापवस्वयो वनस्पतयो माद्यन्तां मूर्धाया अंशयज्ञस्वत्सरो यज्ञपदर्माद्यन्तां समुद्रं वप्रहेणोमि स्वायो निपतिगच्छता
समुद्रं वक्रेणो विस्मायो निर्गच्छदा अक्षत्र प्रजगा भूया सम्मापरासि चिमन्वजा हरति चितपटनि अंजलो पूर्ण पात्रमानुदीरे यथास्यानां प्रजांगधारे प्रयाहि मनुष्य मोक्षं निमृष्टे अवबुद्धस्य तिष्ठति अवबुद्धति अवबुद्धस्य रूपं तत्त्वतिष्ठति भूयिष्ठोदकं शिरसि मार्जयेत् भूयिष्ठोदकं शिरसि मार्जयेत् भूयिष्ठोदकं शिरसि मार्जयेत् अक्षतां शिरसि धारयेत् अक्षतां गर्भ తీసుకురావాలి అక్షతాం శిరసి ధారయేत् అరే నాన్న